ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान्, मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति तिस्रः परिभाषाः अधिकृत्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। परिभाषाणां बाध्यविशेषचिन्तामूलकत्वप्रदर्शनम्, नासिकोदरेति सूत्रेण केन विहितस्य ङीषः निषेधः इति विमर्शः, केन प्राप्तायाः वृद्धेः नेटि इत्यनेन निषेधः, परिभाषायाः ज्ञापकत्वम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति परिभाषायां येन इति पदेन कस्य ग्रहणं, येन इत्यस्य येन कार्येण इत्यर्थः, अथवा येन इत्यनेन तत्र विशिष्य अनेन सूत्रेण प्राप्तस्य इत्येवं रीत्या तत्र द्विधा अर्थवर्णनं कृतम्। अतः बाध्य सामान्यचिन्तापक्षः इति बाध्य विशेषचिन्तापक्षः इति पक्षद्वयम् अस्माकं पुरस्तात् आगतम्। तत्र बाध्य सामान्यचिन्तापक्षे स्वविषये यद्यत् प्राप्तं तत्सर्वं बाध्यते इति सर्वेषां शास्त्राणां, नाम तत्तत् कार्यविधायकानां शास्त्राणां बाधकं भवति अपवादशास्त्रम् इति बाध्यसामान्यचिन्तापक्षः इति। अनेन सूत्रेण विहितकार्यस्यैव अयं बाधकः भवति इति बाध्यविशेषचिन्तापक्षः इति पक्षद्वयं तत्र सूचितमस्ति। तत्र इदानीं बाध्यविशेषचिन्तापक्षे तत्र अनेन सूत्रेण विहितं कार्यम् अस्यैव बाधकं विहितस्य कार्यस्य इदं शास्त्रं बाधकं भवति इति प्रतिपादनवेलायाम् अस्माकं पुरस्तात् केचन सन्देहाः भवन्ति। तेषां सन्देहानां निवारणार्थम् अत्र परिभाषाः निर्दिष्टाः सन्ति। प्रथमतः अत्र सन्देहः उत्पन्नः। एत्येधत्यूट्स् इति सूत्रेण वृद्धिः विधीयते। अवर्णात् एजाद्योः एत्येधत्योः ऊठि च परे वृद्धिः विहिता। उपैति उपैधते प्रष्टौ हः इति उदाहरणानि। अत्र इदं सूत्रं पररूपगुणापवादः इत्यस्ति। येङि पररूपम् इति प्राप्तस्य पररूपस्य गुणस्य च इयं वृद्धिः अपवादः भवति इति। तत्र उपैति इत्यत्र उपायेति इत्यवस्थायां येङि पररूपम् इत्यनेन अवर्णान्तात् उपसर्गात्
येङादौ धातौ परे पररूपमेकादेशः स्यात् इत्यनेन पररूपं प्राप्नोति। तादृशस्य पररूपस्य वृद्धिः बाधिका भवति। अतः अत्र वृद्धिः प्रवर्तते उपैति उपैधते इति रूपे भवतः। प्रस्थ प्लस ऊहः इत्यवस्थायाम् अत्र आद्गुणः इत्यनेन गुणः प्राप्नोति। गुणस्य अपवादतया अनेन वृद्धिः भवति। वृद्धौ प्रष्टौ हः इति रूपं भवति। इदानीम् अत्र संशयः अस्ति, पररूपस्य इयं वृद्धिः अपवादः भवति इत्युक्तं। तर्हि पररूपसामान्यस्य इयं वृद्धिः अपवादः भवति वा, अथवा केनचित् सूत्रेण विहित पररूपस्यैव इयं वृद्धिः अपवादः भवति वा इति संशयः। तत्र एत्येतत्यूट्स् इति सूत्रं षष्ठाध्याय प्रथमपादे 190तमं सूत्रमस्ति। इदम् अपवादसूत्रमस्ति। पररूपसूत्रे द्वेष्टः येङि पररूपम् ओमाङ्गोश्च इति। येङि पररूपम् इति सूत्रं षष्ठाध्याय प्रथमपादे 94तमं सूत्रमस्ति। ओमाङ्गोश्च इति सूत्रं तदनन्तरसूत्रमस्ति, नाम 95तमं सूत्रम् अस्ति। अतः इदानीम् एत्येतत्यूट्स् इति वृद्धिः येङि पररूपमित्यस्य बाधकं भवति वा, ओमाङ्गोश्च इत्यस्य बाधकं भवति वा इति संशयः उत्पन्नः। बाध्यविशेषचिन्तापक्षे एकस्य सूत्रस्यैव इदं सूत्रं बाधकं भवति। तच्च एकं सूत्रं येङि पररूपमिति वा ओमाङ्गोश्च इति वा इति चेत् तदानीम् अत्र बाध्यविशेषचिन्तापक्षे एषा परिभाषा आरब्धा। पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति। पुरस्तात् इत्यस्य पूर्वम् इत्यर्थः। पुरस्तात् इत्यव्ययं पूर्वम् इत्यर्थः। पूर्वं पठितम् अपवादशास्त्रं स्व अव्यवहितम् उत्सर्गशास्त्रं बाधते, न तु व्यवहितम्। प्रकृते एत्येतत्यूट्स् इति अपवादशास्त्र अनन्तरम् अव्यवहितम् उत्सर्गशास्त्रमस्ति येङि पररूपम् इत्येव। अतः येङि पररूपम् इत्यस्यैव एत्येतत्यूट्स् इति सूत्रं बाधकं भवति, न तु व्यवहिते विद्यमानम् ओमाङ्गोश्च इति सूत्रस्य। अतः ओमाङ्गोश्च इति सूत्रविषये एत्येतत्यूट्स् इति वृद्धिः न प्रवर्तते। अतः अ एहि इत्यवस्थायाम् अव एहि इत्यवस्थायां तत्र ओमाङ्गोश्च इत्यनेन पररूपमेव भवति, न तु एत्येतत्यूट्स् इत्यनेन वृद्धिः। तत्र एहि इत्यत्र आङ् इत्युपसर्गपूर्वक इण् धातोः लोट् मध्यमपुरुष एकवचनस्य रूपम् इहि इति। इहि इत्यस्य आ इत्यनेन आङ् इत्यनेन योगे गुणे एहि इति भवति। अतः अत्र आङ् परकत्वात् ओमाङ्गोश्च इत्यनेन पररूपमेव भवति, न तु वृद्धिः। पुरस्तादपवादानन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषायाः स्वीकारात्। परिभाषायाः अर्थः एवं वर्तते। सूत्रपाठक्रमे पठितानि विशेषसूत्राणि स्व अव्यवहितान्येव सामान्यसूत्राणि बाधन्ते, न तु व्यवहितानि इति। परिभाषायाः प्रयोजनं
रामाः इति रूपसिद्धिः। तत्र राम इत्यस्मात् प्रातिपदिकात् प्रथम बहुवचने जस् प्रत्यये जकारस्य चुटु इत्यनेन इत्संज्ञायां लोपे राम अस् इति स्थिते अत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। सवर्णदीर्घविधायकसूत्रम् उत्सर्गशास्त्रं भवति। अतो गुणे इत्यनेन अपदान्तात् अकारात् गुणे परतः पररूपमेकादेशः स्यात् इत्यनेन पररूपं प्राप्नोति। प्रथमयोः पूर्वसवर्णः इत्यनेन अकः प्रथमाद्वितीययोः अचिपरे पूर्वसवर्णदीर्घः एकादेशः स्यात् इत्यनेन पूर्वसवर्णदीर्घः अपि प्राप्नोति। इदानीम् अत्र अकस्सवर्णे दीर्घः इति सूत्रम् उत्सर्गसूत्रम्, प्रथमयोः पूर्वसवर्णः इत्यपि उत्सर्गसूत्रमस्ति। अतो गुणे इति अपवादसूत्रम् अस्ति। इदानीम् अत्र अतो गुणे इति अपवादशास्त्रं स्व अव्यवहितम् अकस्सवर्णे दीर्घ इति सवर्णदीर्घशास्त्रमेव बाधते, न तु व्यवहितं प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घस्य। तत्र कारणम् अकस्सवर्णे दीर्घ इति सूत्रं षष्ठाध्याये प्रथमपादे एकोत्तरैकशतम् अस्ति। प्रथमयोः पूर्वसवर्णः इति सूत्रं द्व्यधिक एकशतम् अस्ति। अतः अव्यवहितं सूत्रमस्ति अतो गुणे इत्यस्य अकस्सवर्णे दीर्घः इति सूत्रम्। अतः अकस्सवर्णे दीर्घ इति सूत्रस्यैव अतो गुणे इति पररूपं बाधकं भवति, न तु प्रथमयोः पूर्वसवर्णः इत्यस्य। अतः अत्र प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घे अनन्तरं ऋत्वे विसर्गे रामाः इति रूपं सिद्ध्यति। एवं बाध्यविशेषचिन्तापक्षे पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषया तत्र निर्णयः कर्तुं शक्यते इति। अत्र अस्य न्यायस्य मूलबीजं किम् इति किञ्चित् वयं परिशीलयामश्चेत् तत्र एवमस्ति। इदानीम् अपवादशास्त्रमस्ति अतो गुणे इति। अतो गुणे इति अपवादशास्त्रं मम बाध्यं शास्त्रं किम् इति शास्त्रस्यापि आकाङ्क्षा उदेति। तदानीम् अव्यवहितं यत् शास्त्रमस्ति उत्सर्गशास्त्रं तद् तत्र अन्वेति। अतः भवतः एतत् सूत्रं बाध्यं सूत्रमस्ति इति बोधयति। तेन आकाङ्क्षा निवृत्ता शान्ता। अतः परस्य पुनः बाधने अस्य आकाङ्क्षा नास्ति। आकाङ्क्षायाः अभावात् परं शास्त्रं बाधितुं न शक्नोति इति। युक्त्यन्तरमपि अत्र अस्माकं कृते ग्रन्थकारः प्रदर्शयति। शास्त्रे विप्रतिषेधे परं कार्यम् इति सूत्रस्य अत्यन्तं वैशिष्ट्यम् अस्ति। परशास्त्रं प्रबलम् इति विप्रतिषेधे परं कार्यम् इति सूत्रं बोधयति। प्रकृते यदि पुरस्ताद् अपवादशास्त्रं स्वव्यवहितम् अव्यवहितम् उभयमपि बाधते चेत् तदानीं यद् व्यवहितं शास्त्रमस्ति तच्च शास्त्रम् अवश्यं परमेव भवति। तादृशस्य परस्य शास्त्रस्य बाधने सति विप्रतिषेधे परं कार्यम् इति शास्त्रस्य बाधः भवति। सति संभवे शास्त्रबाधः न कल्पनीयः इति युक्त्यापि अत्र
अव्यवहितस्यैव उत्सर्गशास्त्रस्य अपवादशास्त्रं बाधकं भवति न तु परस्य व्यवहितस्य इति अस्याः परिभाषायाः सिद्धिः वर्तते इति। तदनन्तरं द्वितीया परिभाषा वर्तते मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति। अत्र एवं स्थितिः अस्ति, स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति सूत्रेण ङीष् विहितः। तत्र स्वाङ्गवाचकेभ्यः ङीष् भवति इत्युक्तं तच्च स्वाङ्गवाचकं पदं यदि संयोगोपधं भवति चेत् तदानीं तस्य ङीष् न भवति इति निषेधः अस्ति। तदनन्तरसूत्रमस्ति नासिकोदरौष्ठजङ्गादन्तकर्णशृङ्गाच्च इति। अनेन सूत्रेण विकल्पेन ङीष् विधीयते। नासिक उदर ओष्ठ जङ्घ दन्त कर्ण शृङ्ग एतेभ्यः। तदनन्तरसूत्रमस्ति नक्रोडादिबह्वचः इति। क्रोडादेः बह्वचश्च स्वाङ्गात् न ङीष् इत्यनेन ङीष् निषेधः वर्तते। तदनन्तरं सहनैविद्यमानपूर्वाच्च सहेत्यादि त्रिकपूर्वात् न ङीष् सह नै विद्यमान एतानि पूर्वाणि सन्ति चेत् तदानीं स्वाङ्गात् न ङीष् इत्यनेन ङीष् निषेधः अस्ति। इदानीम् अत्र अष्टाध्याय्यां सूत्रक्रमः इत्थं वर्तते। तत्र स्वाङ्गाच्चोपसर्जनादसंयोगो नासिकोदरौष्ठजङ्गादन्तकर्णशृङ्गाच्च इति सूत्रं मध्ये अस्ति। चतुर्थाध्याय प्रथमपादे पञ्चपञ्चाशत्तमं सूत्रमस्ति। तस्य पूर्वसूत्रमस्ति स्वाङ्गाच्चोपसर्जनादसंयोगोपधात्। तदनन्तरसूत्रमस्ति नक्रोडादिबह्वचः। ततोपि अनन्तरमस्ति सहनैविद्यमानपूर्वाच्च इति। अत्र नासिका उदर एतयोः द्वयोः बह्वचकत्वात् अत्र नक्रोडादिबह्वचः इत्यनेन निषेधे प्राप्ते अनेन विकल्पेन विधीयते। प्रथमतः किञ्चित् परिभाषायाः अर्थं परिशीलयामः। सूत्रपाठक्रमे सामान्यशास्त्रमध्ये पठितानि विशेषशास्त्राणि नाम अपवादशास्त्राणि स्वापेक्षया पूर्वाण्येव तानि बाधन्ते न तु पराणि इति परिभाषायाः अर्थः। ओष्ठ जङ्घ दन्त कर्ण शृङ्ग एतेभ्यः संयोगोपधत्वात् स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति सूत्रघटक असंयोगोपधात् इत्यनेन निषेधे प्राप्ते नासिकोदरोष्ठजङ्गदन्तकर्णशृङ्गाच्च इत्यनेन विकल्पेन ङीष् विधीयते। अत्र इदानीं परिभाषायाः प्रवृत्तौ कथं भवति इति किञ्चित् परिशीलयामः। अत्र अपवादसूत्रमस्ति नासिकोदरौष्ठजङ्गादन्तकर्णशृङ्गाच्च इति मध्ये पठितमस्ति। अतः अयम् अपवादः स्वस्मात् पूर्ववर्तिनः अर्थात् असंयोगोपधात् इत्यस्य बाधकः भवति अयम् अपवादः। स्वस्मात् उत्तरवर्तिनः सहनैविद्यमानपूर्वाच्च इति सूत्रस्य बाधकः न भवति। यतः सहनैविद्यमानपूर्वाच्च इति सूत्रं परं भवति। अतः परत्वात्
नासिका उदर ओष्ठ जंग दंत कर्ण श्रृंग एतेषां ङीष् विधायकं सूत्रं नासिकोदरोष्ठ जंगादंत कर्ण श्रृंगाच्च इति सूत्रस्य बाधकं न भवति। मध्ये पठिताः अपवादाः पूर्वस्यैव बाधकाः भवन्ति, उत्तरस्य विधेः बाधकाः न भवन्ति इति अत्र नासिकोदरोष्ठ जंगादंतकर्णशृंगाच्च इति सूत्रे भाष्ये एव स्पष्टं वर्तते। तत्र हि इह तावत् नासिकोदर इति बह्वजलक्षणश्च प्रतिषेधः प्राप्नोति सह नैविद्यमानपूर्वलक्षणश्च पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इत्येवम् इयं विभाषा बह्वजलक्षणं प्रतिषेधं बाधिष्यते, सह नैविद्यमानलक्षणं न बाधिष्यते। ओष्ठ जंग दंत कर्ण श्रृंगाच्च इति संयोगोपधलक्षणस्य प्रतिषेधः प्राप्नोति, सह नैविद्यमानपूर्वलक्षणश्च प्राप्नोति। मध्येपवादाः पूर्वान् विधीन् बाधन्ते इत्येवम् इयं विभाषा संयोगोपधलक्षणं प्रतिषेधं बाधिष्यते, सह नैविद्यमानपूर्वलक्षणं न बाधिष्यते इति तत्र भाष्यग्रन्थः अस्ति। तत्र नासिकोदरोष्ठ इति सूत्रे सह नैविद्यमानपूर्वाच्च इति सूत्रे च उभयोः तुल्यबलविरोधः अस्ति इति तुल्यबलविरोधं प्रदर्श्य नासिकोदरे इत्यादि सूत्रम् अपवादत्वात् नक्रोडादिवह्वचः इति सूत्रं स्वाङ्गाच्चोपसर्जनादि संयोगोपधात् इति सूत्रं च बाधते। तथैव सह नैविद्यमानपूर्वाच्च इति सूत्रस्यापि बाधकं भवतु इत्याशङ्कां कृत्वा भाष्यकारः एवम् उक्तवान्। मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति न्यायेन नासिकोदरोष्ठजङ्गादन्तकर्णशृङ्गाच्च इति सूत्रं तस्मात् पूर्ववर्तिनः स्वाङ्गाच्चोपसर्जनाद संयोगोपधात् इति सूत्रस्यैव बाधकं भवति, न तु व्यवहितस्य उत्तरस्य सह नैविद्यमानपूर्वाच्च इत्यस्य बाधकं न भवति इति स्पष्टतया उक्तवान्। एवं रीत्य अस्याः परिभाषायाः उल्लेखः तत्र सूत्रे अस्ति। अस्याः परिभाषायाः बीजं किम् इति चेत् इदानीं मध्ये अपवादशास्त्रमस्ति, अपवादशास्त्रस्य पूर्वम् एकं शास्त्रमस्ति, तदनन्तरम् अपरं शास्त्रम् अस्ति। पूर्वोपस्थितम् उत्सर्गशास्त्रं यदा अपवादशास्त्रं बाधते तदानीम् अपवादशास्त्रस्य आकांक्षा शान्ता। अतः अनन्तरं विद्यमानम् उत्सर्गशास्त्रं बाधितुम् अस्य आकांक्षा शान्ता। अतः उत्तरम् उत्सर्गशास्त्रं न बाधते। एतदेव अस्याः परिभाषायाः बीजमस्ति। एवं रीत्य मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति परिभाषा परिभाषेन्दुशेखरे व्याख्याता। ततः परम् अस्मिन् पाठे तृतीया परिभाषा अस्ति।
अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति। अस्याः परिभाषायाः अवतरणग्रन्थः एवं वर्तते। वा छन्दसि इत्यनेन छन्दसि कार्याणि विकल्पेन भवन्ति इत्युच्यते। अस्य सूत्रस्य पूर्वसूत्रमस्ति सेर्ह्यपि च इति। सेर्ह्यपि च लोटः सेहि हि स्यात् सः अपि च इति। यथा हव इति रूपविषये भूधातोः लोट् लकारे मध्यमपुरुष एकवचने सि प्रत्यये भूसि इति स्थिते कर्तरि स्यपु सार्वधातुकार्धातुकयोः इत्यनेन गुणः अवादेशे सति भवा सि इति स्थिते इदानीं सेर्ह्यपि च इति सूत्रेण लोट् लकारे विद्यमान सि इत्यस्य हि आदेशे सति भव हि इति जाते। तदानीं तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इत्यनेन हि इत्यस्य तातङ्गादेशे भवतात् इति रूपं भवति। तातङ्गादेश अभावपक्षे अतो हेः इत्यनेन अतः परस्य हेः लुक् स्यात् इत्यनेन लुकि भवा इति रूपं भवति। सेर्ह्यपि च इति सूत्रेण लोटः सेः हि आदेशः विहितः, तदनन्तरं हेः अपित्वमपि विधीयते। अतः अत्र इदानीं कार्यद्वयमस्ति, हि आदेशः अपित्वञ्च। तदनन्तरसूत्रमेव वा छन्दसि इत्यस्ति। अतः छन्दसि इदानीं विकल्पः भवति इति चेत् अपित्वस्य वैकल्पिकत्वं वा हेः वैकल्पिकत्वं वा इति चेत् उभयोः वैकल्पिकत्वं वक्तुं शक्यते। कारणम् इदानीम् अत्र वा छन्दसि इत्यनेन विकल्पः नाम पक्षे अभावः खलु। अत्र अभावः बोध्यते। अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणम् इति एकः नियमः अस्ति। अतः इदानीम् अत्र न भवति इति कथयामश्चेत् अपित्वं न भवति वा शेः हिः न भवति वा इति सन्देहः जायते। एवमेव नेटि इति वृद्धि निषेधकं सूत्रम् अस्ति नेटि इति। अयं निषेधः सिचुवृत्तिः परस्मैपदेषु इति सूत्रेण प्राप्तायाः वृद्धेः निषेधो वा वदव्रजहलन्तस्याचः इत्यनेन प्राप्तायाः हलन्तलक्षणायाः वृद्धेः निषेधो वा मृजेर्वृद्धिः इत्यनेन वृद्धिः विधीयते। मृजेः इकः वृद्धिः स्यात् इति तस्याः वृद्धेः निषेधो वा इति। तत्र सिचवृत्तिः परस्मैपदेषु इति सूत्रं सप्तमाध्याये द्वितीयपादे प्रथमम् अस्ति। वदव्रजहलन्तस्याचः इति सप्तमाध्याये द्वितीयपादे तृतीयं सूत्रमस्ति। मृजेर्वृद्धिः इति सूत्रं सप्तमाध्याये द्वितीयपादे चतुर्दशोत्तर 100 सूत्रमस्ति। इदानीं नेटि इति निषेधः कस्य केन सूत्रेण प्राप्तायाः वृद्धेः नेटि इति निषेधः इति संशयः उत्पन्नः। तदानीम् इयं परिभाषा आरब्धा। अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा विधिर्वा भवतु प्रतिषेधो वा भवतु अनन्तरस्यैव अनन्तरस्य इत्यस्य अव्यवहितस्य इत्यर्थः। अव्यवहितस्यैव विधिर्वा भवतु प्रतिषेधो वा। अतः वा छन्दसि इत्यनेन विधीयमानः निषेधः अभावः
अव्यवहितस्यैव अपित्वस्यैव तत्र निषेधः न तु हेः सेः हेः हि आदेशस्य। एवमेव नेटि इति निषेधः अनन्तरस्य शिचुवृत्तिः परस्मैपदेषु इति प्राप्तायाः वृद्धेरेव न तु वदव्रजहलन्तस्याजः इति प्राप्तायाः वा मृजेर्वृद्धिः इति प्राप्तायाः वा न निषेधः इति। अस्याः परिभाषायाः मूलं किम् इति अस्माभिः किञ्चित् परिशीलनीयम्। इदानीम् एकम् अपवादसूत्रमस्ति, ततः पूर्वं किञ्चित् उत्सर्गसूत्रमस्ति, ततोपि पूर्वं किञ्चित् उत्सर्गसूत्रमस्ति इति चिन्तयामश्चेत् तदानीम् अपवादशास्त्रस्य तु बाधः बाध्यं शास्त्रं तु प्रदर्शनीयमेव। अतः प्रथमोपस्थितं यद् बाध्यशास्त्रमस्ति तेन तस्य बाधनेन चारितार्थे पश्चात् उपस्थित व्यवहितबाधे मानाभावः तत्र प्रमाणं किमपि नास्ति इति प्रत्यासत्तिन्यायमूलकत्वम् अस्याः परिभाषायाः। अत्र परिभाषायाम् अंशद्वयमस्ति, विध्यंशः प्रतिषेधांशः। तत्र विध्यंशस्य ज्ञापकमस्ति संख्याव्यादेर्ङीप् इति सूत्रस्थं ङीप् ग्रहणम्। तत्र एवं सूत्राणि सन्ति। ऋन्नेभ्यो ङीप् इति सूत्रं चतुर्थाध्याये प्रथमोपादे पञ्चमं सूत्रमस्ति। तदनन्तरं बहुव्रीहेरूधसो ङीष् इति सूत्रं चतुर्थाध्याये प्रथमोपादे पञ्चविंशतितमं सूत्रम् अस्ति। तदनन्तरं संख्याव्यादेर्ङीप् इति सूत्रम् अस्ति। संख्याव्यादेर्ङीप् इति सूत्रे ङीप् ग्रहणं मास्तु। ऋन्नेभ्यो ङीप् इति सूत्रादेव ङीप् इत्यस्य अनुवृत्तिं स्वीकृत्य तदानीं संख्याव्यादेः इति सूत्रेणैव सिद्धे तत्र ङीप् ग्रहणं व्यर्थम्। तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति अनन्तरस्य विधिः भवति इति। संख्याव्यादेर्ङीप् इति सूत्रे ङीप् ग्रहणं नास्ति चेत् तस्य अव्यवहितं सूत्रं बहुव्रीहेरूधसो ङीष् इति सूत्रं, ततः ङीष् इत्यस्य अत्र अनुवृत्तिः स्यात्। तथा चेत् अनेन ङीष् विधानं स्यात् न तु ङीप् विधानम्। अतः तदर्थं संख्याव्यादेः ङीप् इति सूत्रे ङीप् ग्रहणं कृतम्। इदानीं ङीप् ग्रहणे सति अव्यवहितस्य अनन्तरस्य ङीषः इत्यस्य अत्र अनुवृत्तिः न भवति, अन्यथा तस्य अनुवृत्तिः स्यात्। एवं विध्यंशस्य ज्ञापकं भवति अत्र ङीप् ग्रहणम्। ऋण्येभ्यो ङीप् इत्यतः अनुवृत्त्येव सिद्धे संख्याव्यादेः ङीप् इति सूत्रे ङीप् ग्रहणम् अस्याः परिभाषायाः ज्ञापकं भवति इति ग्रन्थकृदाशयः। निषेधांशः अस्ति द्वितीयः अंशः। निषेधांशस्य ज्ञापकं भवति नक्तिचि दीर्घश्च इति सूत्रे दीर्घग्रहणम्। नक्तिचि दीर्घश्च इति सूत्रेण दीर्घानुनासिकलोपौ निषिध्येते। अनिटां वनतितनोत्यादीनां च दीर्घानुनासिकलोपौ नस्तः क्तिचिपरे इति। यन्तिः रन्तिः इत्युदाहरणे यमधातोः क्तिच् क्तौ च संज्ञायाम् इत्यनेन क्तिच् प्रत्ययः। यमधातुः अनिट् भवति, अतः अत्र आर्धातुकस्येड्वलादेः इत्यनेन ईडागमः न भवति। यमुति इति स्थिते इदानीम् अत्र मकारस्य अनुस्वारः भवति। अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णे सति यन्तिः। एवमेव रमुधातोः रन्तिः इत्येवं रीत्या रूपे भवतः। अत्र दीर्घग्रहणं
नावश्यकं कथम् इति चेत् तदनन्तरं अनुदात्तोपदेशवनिततनोत्यादीनाम् अनुनासिकलोपो झलिक्ङिति इति अनुदात्तोपदेशवनिततनोत्यादीनाम् अनुनासिकलोपो झलिक्ङिति इत्यनेन अनुनासिकलोपः विधीयते। एतच्च सूत्रं षष्ठाध्याये चतुर्थपादे 37तमं सूत्रम् अस्ति। तदनन्तरं नक्तिचि दीर्घश्च इति सूत्रं षष्ठाध्याये चतुर्थपादे 39तमं सूत्रम् अस्ति। अतः यदि नक्तिचि दीर्घश्च इति सूत्रे दीर्घग्रहणं नास्ति चेत् मास्तु दीर्घग्रहणं मास्तु तथा चेत् अनुनासिकस्य क्विजलोक्ङिति इति प्राप्तस्य दीर्घस्य अनुदात्तोपदेशवनिततनोत्यादीनाम् अनुनासिकलोपो झलिक्ङिति इत्यनेन प्राप्तस्य लोपस्य च निषेधः भवत्येव। एवं रीत्या सिद्धे नक्तिचि इत्येव सूत्रं पर्याप्तं, दीर्घग्रहणं व्यर्थं। तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति प्रतिषेधः अनन्तरस्यैव इति। अनन्तरस्यैव प्रतिषेधः इति चेत् अनुदात्तोपदेशवनिततनोत्यादीनाम् अनुनासिकलोपो झलिक्ङिति इति लोपसूत्रमेव अस्य अव्यवहितमस्ति। अतः तस्यैव अत्र प्रतिषेधः स्यात्, न तु दीर्घस्य। अतः दीर्घस्यापि प्रतिषेधः अस्माकम् अपेक्षितः। अतः दीर्घग्रहणं कृतम्। एवं दीर्घग्रहणं स्वांसे चरितार्थं भवति। अतः एवं रीत्या परिभाषायां विद्यमानयोः द्वयोः अंशयोः तत्र ज्ञापकत्वं परिभाषेन्दुशेखरकारेण प्रदर्शितम्। अत्र कश्चन विशिष्टः विचारः कैयटेन उपस्थापितः। क्वचित् मध्येपवादन्यायः अस्ति। मध्येपवादन्यायस्य प्रवृत्तिः भवति। अनन्तरस्य विदर्भा भवति प्रतिषेधो वा इति न्यायस्य प्रवृत्तिः भवति चेत् तदानीं कया परिभाषया व्यवस्था कर्तव्या इति चेत् मध्येपवादन्यायापेक्षया अनन्तरस्य इति न्यायः प्रबलः इति कैयटादीनाम् आशयः अस्ति। तत्र कैयटः एकं स्वीयम् आशयं तत्र एवं प्रदर्शयति। अष्टाभ्य औस् इति सूत्रे कैयटः एवम् उक्तवान्, मध्येपवादन्यायापेक्षया अनन्तरस्येति न्यायः प्रबलः। तत्र अष्टपुत्रः अष्टभार्यः इत्यादि स्थलेषु समासे उत्तरपदपरत्व अवस्थायां सामासिकलुग्बाधकतया प्रसक्तस्य औषादेशस्य वारणाय प्रवृत्तं भाष्यं तत्र इत्थमस्ति। औषघावस्तु लुक् तत्र षड्भ्योऽप्येवं प्रसज्यते अपवादो यस्य विषये यो वा तस्मादनन्तरः इति। औष् अघौ इति तत्र छेदः। अघौ इत्यस्य अनुत्तरपदे इत्यर्थः। अत्र एतद् श्लोकवार्तिकम् अस्ति। अस्य श्लोकवार्तिकस्य व्याख्यावसरे कैयटेन यो वा तस्मादनन्तरः इति प्रतीकं स्वीकृत्य इत्थं व्याख्यानं कृतम्। तत्र अष्टपुत्रः अष्टभार्यः इत्यत्र औषः षड्भ्यो लुकु इत्यनेन लुक् औषः इत्यस्य अनन्तरमस्ति। सुपोधातुप्रातिपदिकयोः इति लुक् द्वितीयाध्याय विहितः अस्ति। अतः सुपोधातुप्रातिपदिकयोः इति लुक् व्यवहितः अस्ति इति। तत्र अष्ट जस् पुत्र जस् इति स्थिते इदानीं जसः षड्भ्यो लुक् इत्यनेन लुक् भवति वा सुपोधातुप्रातिपदिकयोः इत्यनेन लुक् भवति वा इति विचार्य
तत्र षड्भ्यो लुकु इति अव्यवहितः अस्ति, सुपोधातु प्रातिपदिकयोः इति लुकु द्वितीयाध्याये अस्ति, औषः व्यवहितः अस्ति सुपोधातु प्रातिपदिकयोः इति लुकु इत्युक्तम्। ननु मध्येपवादाः इति द्वितीयाध्याय विहितस्यैव लुकः बाधः प्राप्नोति इति उक्त्वा नैष दोषः यत्र द्वावपि व्यवहितौ पूर्वोत्तरौ तत्र पूर्वानुभवाहित संस्कारोपजनित स्मृत्युपारूढस्य पूर्वस्य युक्तः बाधः। यत्र पूर्वानुभवाहित संस्कारोपजनित स्मृत्युपारूढस्य पूर्वस्य तत्र बाधः युक्तः। इह तु अनेकाध्याय व्यवहितः द्वितीयाध्याय विहितः लुक् महता यत्नेन स्मरणीयः अनन्तरस्तु अनुभवनीयः इति स एव बाध्यते। यद्यपि पूर्वमस्ति तथापि अनेकाध्याय व्यवहितः अस्ति, अतः महता यत्नेन स्मरणीयः अनन्तरस्तु अनुभवनीयः इति स एव बाध्यते इति। अनेन कैयटग्रन्थेन मध्ये न्यायद्वय मध्ये अनन्तरस्येति न्यायस्य प्रवृत्तौ युक्तिः प्रदर्शिता। इत्थम् अनयोः द्वयोः न्याययोः मध्ये अनन्तरस्येति न्यायः प्रबलः इति कैयटाचार्यः मन्यते। ग्रन्थकारः एवं वदति, एवं रीत्या द्वयोः परिभाषयोः मध्ये एषा परिभाषा परत्वाद्व्यवस्था इति तथा कदापि वक्तुं न शक्यते। लक्ष्यानुरोधाद्व्यवस्था यथा जातिपक्ष व्यक्तिपक्षौ योः विषये लक्ष्यानुरोधात् क्वचित् जातिपक्षः स्वीक्रियते, क्वचित् व्यक्तिपक्षः स्वीक्रियते, तद्वत् अत्रापि लक्ष्यानुरोधादेव व्यवस्था इत्येव वक्तव्यम् इति ग्रन्थकारः अभिप्रैति। क्वचित् स्वरितत्वप्रतिज्ञा सामर्थ्येन अयं न्यायः बाध्यते। क्वचित् स्थलेषु यद्यपि न प्रवर्तते, कथं कुतः न प्रवर्तते इति चेत् स्वरितत्वप्रतिज्ञा सामर्थ्येन स्वरितेनाधिकारः स्वरितेन कदाचित् न प्रवर्तते, अतः अयं न्यायः एवं रीत्या क्वचित् स्थले न प्रवर्तते। सत्यामस्यां च उपलब्धौ अनन्तरस्यैव बाधेन भाव्यम्। सत्यामस्यां च उपलब्धौ अनन्तरस्यैव बाधेन भाव्यम्। अनन्तरस्यैव बाधः कल्पनीयः, न तु व्यवहितस्य इति। अत्र च प्रमाणमपि ग्रन्थकारः प्रदर्शयति। यथा ऋण्येभ्यो ङीप् इति सूत्रं चतुर्थाध्याये प्रथमपादे पञ्चमं सूत्रमस्ति। तदनन्तरसूत्रमस्ति डाबुवाभ्यामन्यतरस्याम् इति चतुर्थाध्याय प्रथमपादे त्रयोदशं सूत्रमस्ति। डिढ्ढाणै द्वैसजदघ्नै मात्रजतैपटकटैकैक्वरपः इति सूत्रं चतुर्थाध्याये प्रथमपादे पञ्चदशं सूत्रम्। डिढ्ढाणै इति सूत्रे व्यवहितस्य ऋण्येभ्यो ङीप् इत्यस्यापि अनुवृत्तिः स्वीकृता। यद्यपि डाबुवाभ्यामन्यतरस्याम् इति सूत्रं समीपमस्ति, तथापि अनन्तरस्य तत्र डापः अनुवृत्तिम् अस्वीकृत्य व्यवहितस्य ङीपः अनुवृत्तिः स्वीकृता। तत्र कारणं तत्र स्वरितत्वं प्रतिज्ञातम्, अतः डाप् इत्यत्र स्वरितत्वप्रतिज्ञानात् तस्य अत्र अनुवृत्तिः नास्ति इति ग्रन्थकृताशयः। एवमेव अजाद्यतष्टाप् इति सूत्रं चतुर्थाध्याये प्रथमपादे चतुर्थं सूत्रमस्ति। ऋण्येभ्यो ङीप् इति सूत्रं तदनन्तरसूत्रं पञ्चमम् अस्ति। अनयोः उभयोरपि अनुवृत्तिः नषट्स्वस्रादिभ्यः इत्यत्र स्वीकृता। नषट्स्वस्रादिभ्यः इत्यनेन षट्सम्यकेभ्यः स्वस्रादिभ्यश्च ङीप् टापौ नस्तः इत्यनेन ङीप् टापोः उभयोरपि तत्र निषेधः कृतः। तत्र व्यवहितस्य टापः अपि अत्र अनुवृत्तिः स्वीकृता, समीपस्य ङीपः अपि अनुवृत्तिः स्वीकृता। अतः
स्वरितत्वप्रतिज्ञानात् अत्र क्वचित् एषा परिभाषा न प्रवर्तते इत्येव कल्पना कर्तव्या इति ग्रन्थकृदाशयः।